मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्न सुप्रभातम् स्वागतम् सर्वेभ्यः शुभस्वागतम्। सप्तमकक्षायाः अमृतम् संस्कृतम् इति पाठस्य अभ्यासं सम्पादयन्तः स्मः। वेलकम टू ऑनलाइन क्लासेस। टुडे इन सेवेंथ क्लास वी आर डिस्कसिंग अबाउट द एक्सरसाइजेस ऑफ द लेसन अमृतम् संस्कृत। द फर्स्ट एक्सरसाइज वाज उच्चारण कुरुता। देन वी हैड प्रश्नानां एकपदेन उत्तराणि लिखता। तृतीय अभ्यास प्रश्नानां उत्तराणि एकवाक्येन लिखता। अनन्तरं अस्माभिः इकारान्त स्त्रीलिंग शब्दरूपं अधिकृत्य रिक्तस्थानानि पूरयत इति अभ्यासः समाप्तः। पुनरेकवारं भवतां स्पष्ट अवगमनार्थं एकवारं अहम् इकारान्त मति शब्दं वदामि। ऐ होप व्हाट द होमवर्क ऐ हैव गिवन यू ऑल ऑफ यू डन इट थरोली। दिस इज वेरी इंपॉर्टेंट। प्लीज नोट डाउन ऑल दीज वर्ड्स एंड राइट देयर शब्दास सो इट विल बिकम ईजी फॉर यू टू मेमोराइज। मति ही मति मतयः मतिम मति मति ही मत्या मतिभ्याम मतिभिः मत्यै मतये मतिभ्याम मतिभ्यः मत्याः मतेः मतिभ्याम मतिभ्यः मत्याः मतेः मत्योः मतीनां मत्याम मतौ मत्योः मतिषु। हे मते हे मति हे मतयः इति इकारान्त स्त्रीलिंग शब्दः अस्माभिः संपादितः आसीत्। ई होप ऑल ऑफ यू रिटन इट वेल। इदानीं रेखांकितानि पदानि अधिकृत्य प्रश्न निर्माणं कुरुताम्। संस्कृते ज्ञान विज्ञानयोः निधिः सुरक्षितोस्ति। निधिः इकारान्त पुल्लिंग शब्दः हरि शब्दवत्। सो it is not so easy to identify the linga and vachana in Sanskrit as well as Hindi, so for that you have to need little more practice na gnanam to kevalam adhyayaneeva labhyate, there is no shortcut for the knowledge, by studying only you will get अंडरस्टुड। निधि इकारांत पुल्लिंग शब्द अस्ति। संस्कृते ज्ञान विज्ञानयोः निधिः सुरक्षितोस्ति। प्रश्न निर्माण कुर्मः। संस्कृते ज्ञान विज्ञानयोः कः सुरक्षितोस्ति। निधिः कः। संस्कृतमेव संगणकस्य कृते सर्वोत्तमा भाषा। संगणकस्य इति षष्ठी विभक्ति एकवचनम्। अत्रैव प्रश्नः अपि अस्ति। संस्कृतमेव लास्ट टू वर्ड्स कस्य कस्य कृते सर्वोत्तमा भाषा। संगणकस्य कस्य। शल्यक्रियायाः वर्णनं संस्कृतसाहित्ये अस्ति। शल्यक्रिया मीन्स सर्जरी। सर्जरी इज वेरी वेल एक्सप्लेन्ड इन संस्कृत लिटरेचर। संस्कृत साहित्ये सप्तमी विभक्ति एकवचन। शल्यक्रियायाः वर्णनं कस्मिन् अस्ति अथवा शल्यक्रियायाः वर्णनं कुत्र अस्ति। कुत्र इति स्पष्टं भविष्यति। वरिष्ठान् प्रति अस्माभिः प्रियं व्यवहर्तव्यम्। वरिष्ठान् वरिष्ठः वरिष्ठौ वरिष्ठाः वरिष्ठं वरिष्ठौ वरिष्ठान् द्वितीया विभक्ति बहुवचनं। कः कौके कं कौ कान्। सो इट विल बिकम कान् प्रति अस्माभिः प्रियं व्यवहर्तव्यम्। कान् कान् प्रति अस्माभिः प्रियं व्यवहर्तव्यम्। उदाहरणानुसारं पदानां विभक्तिं वचनं च लिखत। सो नाउ यू शुड टेल मी द क्लियर विभक्ति एंड वचन ऑफ दीज वर्ड्स।
संस्कृतेः षष्ठी विभक्ति एकवचन। गति ही इकारांत स्त्रीलिंग गति शब्द गति ही गति गतयः। सो प्रथमा विभक्ति एकवचनम्। नीतिम इकारांत स्त्रीलिंग नीति शब्द नीति ही नीति नीतयः। नीतिम द्वितीया विभक्ति ही एकवचनम्। सूक्तयः सूक्ति ही सूक्ति सूक्तयः प्रथमा विभक्ति बहुवचन। सूक्तयः इति प्रथमा विभक्ति बहुवचनम् भवति। शान्त्या शान्ति ही शान्ति शान्तयः शान्तिम् शान्ति शान्ति ही शान्त्या। तृतीया विभक्ति ही एकवचनम्। तृतीया विभक्ति एकवचनम्। प्रीत्यै प्रीतिः प्रीति प्रीतयः प्रीतिं प्रीति प्रीतिः प्रीत्या प्रीतिभ्यां प्रीतिभिः प्रीत्यै। चतुर्थी विभक्ति एकवचनम्। चतुर्थी विभक्ति एकवचनम्। मतिषु मतिः मति मतयः मतिं मति मतिः मत्या मतिभ्यां मतिभिः मत्यै मतये मतिभ्यां मतिभ्यः मत्याः मतेः मतिभ्यां मतिभ्यः मत्याः मतेः मत्योः मतीनां मत्यां मतौ मत्योः मतिषु। एवं सप्तमी विभक्ति बहुवचनम्। सप्तमी विभक्ति बहुवचनम् भवति। अग्रे चलामः। यथा योग्यं संयोजयता। सो यथादृशं फिल इन द ब्लैंक सॉरी मैच द फॉलोइंग इट विल कम इन द हाफ इयरली एग्जाम टू। यथा योग्यं संयोज्य लिखता। कौटिल्येन किं लिखितम्? अर्थशास्त्रं रचितम्। फॉर वन first word here, third one is the answer. So you have to write in front, don't write here 1, 2 like this numbers, or don't draw reverse from here zigzag. No, Kautilyena in example, in exam if it is given like this yojayata, you have to see the question paper, then write Kautilyena in the front. Arthashastram rachitam. चिकित्सा शास्त्रे चरक सुश्रुतयोः योगदानम्। इन द मेडिसिन द कंट्रीब्यूशन ऑफ चरक एंड सुश्रुत। शून्यस्य आविष्कर्ता आर्यभट्टः। शून्यस्य आविष्कर्ता आर्यभट्टः। संस्कृतम् ज्ञान विज्ञान पोषकम्। संस्कृतम् ज्ञान विज्ञान पोषकम्। सूक्तयः सूक्तयः किं कुर्वन्ति? अभ्युदयाय प्रेरयन्ति। सूक्तयः अभ्युदयाय प्रेरयन्ति। एवम् अस्माभिः अभ्यासः सम्पादितः अस्ति। पुनरेकवारं पठामि। कौटिल्येन अर्थशास्त्रं रचितं। चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं। शून्यस्य आविष्कर्ता आर्यभट्टः। संस्कृतं ज्ञानविज्ञानपोषकं। सूक्तयः अभ्युदयाय प्रेरयन्ति। सूक्तयः अभ्युदयाय प्रेरयन्ति। पुनरेकवारम् अभ्यासं पश्यामः। अभ्यासः उच्चारणं कुरुता। उपलब्धासु चिकित्साशास्त्रं भौगोलशास्त्रं विद्यमानाः सङ्गणकस्य वैशिष्ट्यं वाङ्मये अर्थशास्त्रम्। एतेषां प्रश्नानाम् एकपदेन उत्तराणि लिखत। का भाषा प्राचीनतमा? संस्कृतभाषा। शून्यस्य प्रतिपादनं कः अकरोत्? आर्यभट्टः। कौटिल्येन रचितं शास्त्रं किम्? अर्थशास्त्रम्।
कस्याः भाषायाः काव्यसौन्दर्यम् अनुपमं संस्कृतभाषायाः काः अभ्युदयाय प्रेरयन्ति सूक्तयः प्रश्नानाम् उत्तराणि एकवाक्येन लिखताम् सङ्गणकस्य कृते सर्वोत्तमा भाषा का सङ्गणकस्य कृते सर्वोत्तमा भाषा संस्कृतभाषा संस्कृतस्य वाङ्मयं कैः समृद्धमस्ति संस्कृतस्य वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धम् अस्ति संस्कृतं किं शिक्षयति संस्कृतं आत्मवत् व्यवहारं कर्तुं शिक्षयति अस्माभिः संस्कृतं किमर्थं पठनीयम् अस्माभिः संस्कृतं स्वस्य समाजस्य च परिष्कारार्थं पठनीयम् इकारान्तस्त्रीलिङ्गशब्दम् अधिकृत्य रिक्तस्थानानि पूरयत गतिः गति गतयः मतिः मति मतयः बुद्धिं बुद्धि बुद्धिः प्रीतिं प्रीति प्रीतिः नीत्या नीतिभ्यां नीतिभिः शान्त्या शान्तिभ्यां शान्तिभिः मत्यै मतये मतिभ्यां मतिभ्यः प्रकृत्यै प्रकृतये प्रकृतिभ्यां प्रकृतिभ्यः कीर्त्याः कीर्तेः कीर्तिभ्यां कीर्तिभ्यः गीत्याः गीतेः गीतिभ्यां गीतिभ्यः सूक्तेः सूक्त्याः सूक्त्योः सूक्तीनां कृतेः कृत्याः कृत्योः कृतीनां धृति धृतौ धृत्यां धृत्योः धृतिषु भीति भीतौ भीत्यां भीत्योः भीतिषु सप्तम असंबोधनं हेमते हेमति हेमतयः रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुत संस्कृते ज्ञानविज्ञानयोः निधिः सुरक्षितोस्ति संस्कृते ज्ञानविज्ञानयोः कः सुरक्षितोस्ति संस्कृतमेव सङ्गणकस्य कृते सर्वोत्तमा भाषा संस्कृतमेव कस्य कृते सर्वोत्तमा भाषा शल्यक्रियायाः वर्णनं संस्कृतसाहित्ये अस्ति शल्यक्रियायाः वर्णनं कुत्र अस्ति वरिष्ठान् प्रति अस्माभिः प्रियं व्यवहर्तव्यं कान् प्रति अस्माभिः प्रियं व्यवहर्तव्यम् उदाहरणानुसारं पदानां विभक्तिं वचनञ्च लिखत संस्कृतेः षष्टि एकवचनं गीतिः प्रथम एकवचनं नीतिं द्वितीय एकवचनं सूक्तयः प्रथम बहुवचनं शान्त्या तृतीया विभक्ति एकवचनं प्रीत्यै चतुर्थी विभक्ति एकवचनं मतिषु सप्तमी विभक्ति बहुवचनं यथा योग्यं संयोज्य लिखत अन्तिमः अभ्यासः अस्ति कौटिल्येन अर्थशास्त्रं रचितं चिकित्साशास्त्रे चरक सुश्रुतयोः योगदानं शून्यस्य आविष्कर्ता आर्यभटः संस्कृतं ज्ञानविज्ञानपोषकं सूक्तयः अभ्युदयाय प्रेरयन्ति सूक्तयः अभ्युदयाय प्रेरयन्ति एवम् अस्माभिः त्रयोदशः पाठः अमृतं संस्कृतम् अस्माभिः अमृतं संस्कृतम् इति पाठः सम्यक् अधीतः अस्ति एवं त्रयोदशः पाठः समाप्तः भवतु शुभदिनं भवतु अनुदिनं धन्यवादाः परीक्षायां मया यथा पूर्वमेव निर्दिष्टम् अस्ति तथैव आगमिष्यति श्रद्धया लिखन्तु यथा योग्यं PDF माध्यमेनैव भवन्तः उत्तराणि प्रेषयन्तु भवतु शुभदिनं भवतु अनुदिनं धन्यवादाः एतस्य पाठस्य अनन्तरम् अहं पूर्वपाठान् प्रसारयामि ऐ विल् बि सेण्डिङ्ग् यू द प्रीवियस् वीडियोस् टु विच् विल् हेल्प् यू फार् युवर् एक्साम्स् सो फ्रम् दि सेकेण्ड् आन्वर्ड्स् मिड् टर्म् एक्साम्स् आर् स्टार्टिङ्ग् सो प्लीस् रिवैज़
and learn better. Dhanyavadaha. All the lessons which are covered till today will come for the examination. Bhavatu Shubhadinam, Bhavatu Anudinam, don't get panic. Question paper will be easy because you have studied very well. Dhanyavad.